अथाष्टमोऽध्यायः। ऋषय ऊचुः सन्देहोऽत्र महाभाग कथायां तु महाद्भुतः वेदशास्त्रपुराणैश्च निश्चितं तु सदा बुधैः ब्रह्मा विष्णु चतुर्दश त्रयो देवा सनातनाः नादपरतरं किञ्चित् ब्रह्माण्डेऽस्मिन् महामते ब्रह्मा सृजति लोकान् वै विष्णुप्राध्यखिलं जगत् रुद्रसंहरते काले त्रय एतेऽत्र कारणम् एका मूर्तिस्त्रयो देवा ब्रह्म विष्णु महेश्वराः रजसत्त्वतमोभिश्च संयुधा कार्यकारकाः तेषां मध्ये हरिश्रेष्ठो माधवः पुरुषोत्तमः आदिदेवो जगन्नाथः समर्थः सर्वकर्मसु नान्यकोऽपि समर्थोऽस्ति विष्णोरतुलसेजसः स कथं स्थापितः स्वामी विवशो योगमायया क्वगदं तस्य विज्ञानं जीवदश्चेष्टिदं कुतः सन्देहोऽयं महाभाग कथयस्व यथा शुभं का सा शक्तिपुरा प्रोक्ता यया विष्णुर्जितप्रभुः कुतो जाता कथं शक्ता का शक्तिर्वद सुव्रता यस्तु सर्वेश्वरो विष्णुर्वासुदेवो जगद्गुरुः परमात्मा परानन्दः सच्चिदानन्दविग्रहः सर्वकृत् सर्वभृत्स्रष्टा विरजः सर्वगः शुचिः स कथं निद्रया नीतः परतन्त्रः परात्परः एतदाश्चर्यभूतो हि सन्देहो न परन्तप छिन्दिनानासिनासूत व्यासशिष्यमहामते सूत उवाच कसन्देहं विरत्येनं त्रैलोक्ये सच्चराचरे मुह्यन्ति मुनयः कामं ब्रह्मपुत्रा सनातनाः नारदः कपिलश्चैव प्रश्नेऽस्मिन् मुनिसत्तमाः किं ब्रवीमि महाभागाः दुर्घटेऽस्मिन् विमर्शने देवेषु विष्णुकथितः सर्वगः सर्वपालकः यदो विराडितं सर्व उल्पन्नं सचराचरं ते सर्वे समुपासन्ते नत्वा देवं परात्परं नारायणं हृषीकेशं वासुदेवं जनार्दनं तदा केचिन्महादेवं शङ्करं शशिशेखरं त्रिनेत्रं पञ्चवक्त्रं च शूलपाणिं वृषध्वजं तदा वेदेषु सर्वेषु गीतं नाम्ना त्रयम्बकं कर्पद्दिनं तञ्जवक्त्रं गौरीदेहार्धधारिणं कैलासवासनिरतं सर्वशक्तिसमन्वितं भूतवृन्दयुतं देवं दक्षयज्ञविघातकं तदा सूर्यं वेदविदः सायं प्रातर्दिने दिने मध्याह्ने महाभागाः स्तुवन्ति विविधैस्तवैः यदा वेदेषु ते सर्वेषु सूर्योपासनमुत्तमं परमाम्नेति विख्यातं नाम तस्य महात्मनः अग्नि सर्वत्र वेदेषु संस्तुतो वेदवित्तमैः इन्द्रश्चापि त्रिलोकेषु वरुणश्च तथा परः यदा गङ्गा प्रवाहैश्च बहुभिः परिवर्तते तदैव सर्ववेदेषु विष्णु प्रोक्तो महर्षिभिः त्रीण्येव प्रमाणानि पठितानि सुपण्डितैः प्रत्यक्षं चानुमानं च शाब्दं चैव तृतीयकं चत्वार्येवेतरे प्राहुरुपमानयुतानि च अर्थापत्तियुतान्येन्ये पञ्चः प्राहुर्महादियः सप्त पौराणिकाश्चैव प्रवदन्ति मनीषिणः एतैः प्रमाणैः दुर्ज्ञेयं यद्ब्रह्म परमं तयत् वितर्कश्चास्त्रकर्तव्यो बुद्ध्या चैवागमे च निश्चयात्मिकया युक्त्या विचार्यश्च पुनः पुनः प्रत्यक्षतस्तु विज्ञान चिन्त्यं मदिमदां सदा दुष्टान्तेनापि सततं शिष्टमार्गानुसारिणा विद्वांसो विवदन्त्येवं पुराणै परिगीयते द्रूहिणे सृष्टिशक्तश्च हरौ पालनशक्तिदां हरे संहारशक्तिश्च सूर्ये शक्तिप्रकाशिका धराधरणशक्तिश्च शेषे कूर्मे तदैव साध्या शक्तिपरिणिता सर्वस्मिन् या प्रतिष्ठिता दाहशक्तिस्तदा वह्नौ समीरे पौरप्रेमात्मिका शिवोऽपि शवदां यादि कुण्डलिन्या विवर्जितः शक्तिहीनस्तु यः कश्चित् समर्थस्मृदो बुधैः
एवं सर्वत्र भूतेषु स्थावरेषु चरेषु च ब्रह्मादिस्तम्भपर्यन्तं ब्रह्माण्डेऽस्मिन् महातपाः शक्तिहीनं तु निन्द्यं स्यात् अस्तु मात्रं चराचरं शक्तशत्रुविजये गमने भोजने तदा एवं सर्वगदा शक्तिः सा ब्रह्मेदि विविच्यते सोपास्याभिविधैः सम्यक् विचार्य सुधिया सदा विष्णौ च सात्विकी शक्ति तया हीनोऽप्यं कर्म कृत द्रुहिणे राजसी शक्तिर्यया हीनोऽस्य सृष्टिकृत शिवे च तामसी शक्ति तया संहारकारकः इत्युह्यं मनसा सर्वं विचार्य च पुनः पुनः शक्ति करोति ब्रह्माण्डं सा वै पालयदेखिलम् इच्छया संहरत्येषा जगते तच्चराचरं न विष्णेर्न हरः शक्तो न ब्रह्मा न च पावकः न सूर्यो वरुणः शक्तः स्वे स्वे कार्यो कथञ्चन तया युक्ता हि कुर्वन्ति स्वानि कार्याणि ते सुराः सैव कारणकार्येषु प्रत्यक्षेणावगम्यते सगुणा निर्गुणा साधु द्विधा प्रोक्ता मनीषिभिः सगुणा रागिभिः सेव्या निर्गुणा तु विरागिभिः धर्मार्थकाममोक्षाणां स्वामिनी सा निराकुला ददाति वाञ्छितान् कामान् पूजिता विधिपूर्वकं न जानन्ति जना मूढा तां तदा मायया वृताः जानन्दोऽपि नरा केचित् मोहयन्ति परानपि पण्डिता स्वोदरार्थं वै पाखण्डन्ति पृथक् पृथक् प्रवर्तयन्ति कलिना प्रेरिता मन्दचेतसः कलावास्मिन् महाभागा नानावेदसमुद्धिताः नान्ये युगे तदा धर्म वेदवाक्या कथञ्चन विष्णुश्चर्यदशावुग्रं तपोवार्ष्णाद्यनैषकः ब्रह्माहरस्त्रयो देव ध्यायन्तः कमपि ध्रुवं कामयाना सदा कामं ते त्रयः सर्वदैः यजन्ति यज्ञान् विविधान् ब्रह्म विष्णुर्महेश्वराः ते वै शक्तिं परा देवीं ब्रह्माख्यां परमात्मिकां ध्यायन्ति मनसा नित्यं नित्यां मत्वा सनातनीं तस्मात् शक्तिः सदा देव्या विद्विकृतनिश्चयैः निश्चयः सर्वशास्त्राणां ज्ञातव्यो मुनिसत्तमाः कृष्णाच्छ्रुतं मया चैत तेन ज्ञातं तु नारदाद् पितु सकाशास्तेनापि ब्रह्मा विष्णुर्व्याकृतः नाश्रतोऽव्यं च मन्तव्यम् अन्वेषां वचनं बुधैः शक्तिरेव सदा सेव्या विद्विकृतनिश्चयैः प्रत्यक्षम् अभिद्रष्टव्यम् अशक्तस्य विचेष्टितम् अध सर्वेषु भूतेषु ज्ञातव्या शक्तिरेव हि इति श्रीदेवी भागवते प्रथमस्कन्धे अष्टमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।